श्री आञ्जनेय अष्टोत्तरशतनामावली। ॐ आञ्जनेयाय नमः। ॐ महावीराय नमः। ॐ मारुतात्मजाय नमः। ॐ तत्त्वज्ञानप्रदायकाय नमः। ॐ हनुमते नमः। ॐ सीतामुद्राप्रदायकाय नमः। ॐ अशोकवनविच्छेत्रे नमः। ॐ सर्वमायाविभञ्जनाय नमः। ॐ सर्वबन्धविमुक्त्रे नमः। ॐ रक्षोविध्वंसकारकाय नमः। ॐ परविद्यापरिहाराय नमः। ॐ परशौर्यविनाशाय नमः। ॐ परमन्त्रनिराकर्त्रे नमः। ॐ परमन्त्रभेदकाय नमः। ॐ सर्वग्रहविनाशिने नमः। ॐ भीमसेनसहायकृतेने नमः। ॐ सर्वदुःखहराय नमः। ॐ सर्वलोकचारिणे नमः। ॐ मनोजवाय नमः। ॐ पारिजातद्रुमूलस्थाय नमः। ॐ सर्वमन्त्रस्वरूपाय नमः। ॐ सर्वतन्त्रस्वरूपाय नमः। ॐ सर्वयन्त्रात्मिकाय नमः। ॐ कपीश्वराय नमः। ॐ महाकायाय नमः। ॐ सर्वरोगहराय नमः। ॐ प्रभवे नमः। ॐ बलसिद्धिकाराय नमः। ॐ सर्वविद्यासम्पत्प्रदायकाय नमः। ॐ कपिसेनकाय नमः। ॐ भविष्यच्चरुराणाय नमः। ॐ कुमारब्रह्मचारिणे नमः। ॐ रत्नकुण्डलदीप्तिमते नमः। ॐ सञ्चलद्वारसन्नद्धलम्बाननान शिखरोज्ज्वलाय नमः। ॐ गन्धर्वविद्यातत्त्वज्ञानाय नमः। ॐ महाबलपराक्रमाय नमः। ॐ कारागृहविमोक्त्रे नमः। ॐ शृङ्खलाबन्धविमुक्ताय नमः। ॐ सागरोत्तकाय नमः। ॐ प्रज्ञा नमः। ॐ रामदूताय नमः। ॐ प्रजापतये नमः। ॐ वानराय नमः। ॐ केसरीसुताय नमः। ॐ सीताशोकनिवारणाय नमः। ॐ अञ्जनागर्भसम्भूताय नमः। ॐ बालार्कसदृशाय नमः। ॐ विभीषणप्रियकराय नमः। ॐ दशग्रीवकुलान्तकाय नमः। ॐ लक्ष्मणप्राणदात्रे नमः। ॐ वज्रकायाय नमः। ॐ महाज्युतये नमः। ॐ चिरञ्जीवियने नमः। ॐ रामभक्ताय नमः। ॐ दैत्यकार्यविघाताय नमः। ॐ अक्षहन्त्रे नमः। ॐ काञ्चनाभाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ महातपाय नमः। ॐ लङ्किनीभञ्जनाय नमः। ॐ श्रीमते नमः। ॐ सिंहिकाप्राणभञ्जनाय नमः। ॐ गन्धमाधवशैलस्थाय नमः। ॐ लङ्कापुरविदाहकाय नमः। ॐ सुग्रीवसचिवाय नमः। ॐ धीराय नमः। ॐ शूराय नमः। ॐ दैत्यकुलान्तकाय नमः। ॐ सुरार्चिताय नमः। ॐ महातेजाय नमः। ॐ रामचूडामणिप्रदायकाय नमः। ॐ कामरूपाय नमः। ॐ पिङ्गलाक्षाय नमः। वार्धिमैनाकपूजिताय नमः। ॐ कबलीकृतमार्ताण्डमण्डलाय नमः। विजितेन्द्रियाय नमः। ॐ रामसुग्रीव सन्धात्रे नमः। महारावणमर्दनाय नमः। ॐ स्फटिकाभाय नमः। ॐ वागदीशाय नमः। ॐ नव्यव्याकृतिपण्डिताय नमः। ॐ चतुर्बाहुवे नमः। ॐ दीनबन्धुवे नमः। ॐ महात्मने नमः। ॐ भक्तवत्सलाय नमः। ॐ सञ्जीवनगाहत्रे नमः। ॐ शुचये नमः। ॐ वाग्मिने नमः। ॐ दृढव्रताय नमः। ॐ कालनेमिप्रमथनाय नमः। ॐ हरिमर्कटमर्कटाय नमः। ॐ दान्ताय नमः। ॐ शान्ताय नमः। ॐ प्रसन्नात्मने नमः। ॐ शतकण्ठमदापहृते नमः। ॐ योगिने नमः। ॐ रामकथालोलाय नमः। ॐ सीतान्वेषणपण्डिताय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनकाय नमः। ॐ रुद्रवीर्यसमुद्भवाय नमः। ॐ इन्द्रज्वितयोगितामोघ ब्रह्मस्त्रनिवारणाय नमः। ॐ पार्दध्वजाग्रवासिने नमः। ॐ सरपञ्जरविभेदकाय नमः। ॐ दशबाहवे नमः। ॐ लोकपूज्याय नमः। ॐ जाम्बवत्प्रीतिवर्धनाय नमः। ॐ सीतासमेत श्रीरामपादसेव धुरन्धराय नमः। इति श्री आञ्जनेय अष्टोत्तरशतनामावली सम्पूर्णम्।